ॐ श्रीगणेशाय नमः अथ हनुमान वडवानरस्तोत्रा विनियोगः ॐ अस्य श्री हनुमान हनुमान् वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकम् मम सकल राजकुल समोहनार्थे मम समस्तरोगप्रशमनार्थम् आयु आरोग्य ऐश्वर्यादिव्यर्थम् समस्तपापछयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमाद् वाड्वानल्स्तोत्रं अहं करिष्ये ध्यानाम् मनोजवं मारुततुल्यवेगम् बोद्धिमतां जितेन्द्रियम्बोद्धिमतां वातात्मजं वातात्मजम्बानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये ॐ राम ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रं सकलदिग्मण्डलं यशोवितान् वज्रदेह रुद्रावतारं लङ्कापुरी दहय उमा अर्गलमन्त्र उददिबन्धनम् दशशिरः कृताङ्क सीतास्वसन वायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकरकविसैन्यप्रकार सुग्रीवसाहर्करणप्रवतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापग्रहवारण सर्वजरोचट्टान् डाकनीशाकनी विद्वन्सन् ॐ राम ह्रीं ॐ नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय ग्रहमण्डलसर्वभूतमण्डल सर्वपितासमण्डलोच्चाटन भूत सर्व भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्रयाहिकज्वर चतुर्थार्तिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर माहेश्वरवैष्णवाञ्ज्वरान् छिन्दी प्रेत पिचायान उच्चाटय उच्चाटय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते डाकनी डाकनीडाकनीनां विषमदुष्टानां सर्वं विषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालाय ज्वालाय प्रहारय प्रहारय सकलमायां भेदय भेदय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटन् परबलं शोभय शोभय सकलवधन मोक्षणं कुरु कुरु शिरः शूल गुल्मशूल निर्मूलय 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 नागपासानन्तवासुकी तक्षकरकोटकालियाना यक्षकुलजगत रात्रिचर दिवाचर विसं कुरु कुरु स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते राजभय चोरभय परतंत्र छेदय छेदय सर्वशत्रुनाशय नाशय असाध्यं साधय साधय हूं फट स्वाहा ॐ श्रीगणेशाय नमः अथ श्रीहनुमान् वडवानरस्तोत्राम् विनियोगः ॐ अस्य श्री, श्री हनुमान्वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वडवानलदेवता रां बीजम् ह्रीं शक्तिं सौं कीटकम् मम समस्त विगन दोस सत्रु सकल राजकुल समोहनार्थे मम समस्तरोगप्रशमनार्थम् आयु आरोग्य सीता समस्तपापछयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमाद् जपम जपमहं करिष्ये ध्याना मनो जवं बोद्धिमतां जितेन्द्रियम्बोद्धिमतां वातात्मजं वातात्मजम्बानरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये ॐ रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रं सकलदिग्मण्डलं यशोवितान् धवलीकृतजगत्त्रित्रय वज्रदेहरुद्रावतारं लङ्कापुरी दहय उमा अर्गलमन्त्र उददिबन्धनं दशशिरः कृताङ्क सीता स्वसनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकरकपिसैन्यप्रकार सुग्रीवसाहर्करणप्रवतोत्पाटन कुमार कुमारब्रह्मचारीन् गम्भीरनाद चट्टान दाकनी साकनी विद्वन्सन् ॐ राम रिंग ॐ नमो भगवते महावीर सर्व सर्वदुःख ख निवारणाय ग्रहमण्डलसर्वभूतमण्डल सर्वपितासमण्डलोच्चाटन भूत सर्व भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्रयाहिकज्वर चतुर्थार्तिकज्वर सन्तापज्वर विषमज्वर ताप ज्वर माहेश्वर पज्वर माहेश्वरवैष्णवाञ्ज्वरान् छिन्दी छिन्दीक्षय ब्रह्मराक्षस भूतप्रेतपिचायान् उच्चाटय उच्चाटय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं हह आं हां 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 ॐ शौं ऐहि ऐहि ॐ हम ॐ हं ॐ नमो भगवते श्रीमहाहनुमते डाकनी डाकनीनां विषमदुष्टानां सर्वं विषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालाय ज्वालाय प्रहारय प्रहारय मायां भेदय भेदय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटन् परबलं शोभय शोभय सकलवधन मोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नाग वासुकी यक्षकुल जगत रात्रिचर दिवाचर सर्वान्निविषं कुरु कुरु स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते राजभय चोरभय छेदय सर्व शत्रु नाशय असाध्यं साधय साधय हूं फट स्वाहा ओम श्री श्रीगणेश नमः अथ श्री हनुमान् वढवानरस्तोत्रा विनियोगः ॐ अस्य श्री हनुमानवढवानरस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम सर्व सर्वसत् सकल राजकुल समोहनार्थे मम समस्त समस्तरोगप्रशमनार्थम् आयु आरोग्य समस्त सीता समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमान् जपं महं करिष्ये ध्यानाम् जवं मारुततुल्यवेगं जितेन्द्रियं बोद्धिमतां वरिष्ठाम् वानरयोतमुख्यं श्रीरामदूतं शरणं प्रपद्ये ॐ राम ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकल। दिग्मण्डलं यशोवितान् धवलीकृतजगत्त्रित्रय वज्रदेहरुद्रावतारं लङ्कापुरी दहय उमा अर्गलमन्त्र उददिबन्धनं दशशिरः कृताङ्क सीता स्वसनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकरकपिसैन्यप्रकार सुग्रीवसाहर्कर्णपर्वतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापग्रहवारण सर्वजरोचट्टान् दाकनी सांकनी विद्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय सर्व भूत सर्वपितासमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्वया द्वयाहिकज्वर त्रयाहिकज्वर चतुर्थार्तिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वरवैष्णवाञ्ज्वरान् छिन्दी छिन्दीक्षय ब्रह्मराक्षस भूतप्रेतपिचायान् उच्चाटय उच्च टय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते ॐ ह्रीं ह्रूं ह्रैं ह्रौं हः श्री श्रीमहाहनुमते श्रवणचक्षुरभूतानां डाकनीडाकनीनां विषमदुष्टानां सर्वं विषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय सोसय सोसय मोहय मोहय ज्वालाय ज्वालाय प्रहारय प्रहारय सकलमायां भेदय भेदय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटन परबलं शोभय शोभय सकलवधन मोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाशानन्तवासुकी तक्षकरकोटकालियाना रात्रिचर दिवाचर सर्वान्निविषं कुरु कुरु स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते राजभय चोरभय छेदय छेदय सर्वशत्रुनाशय नाशय असाध्यं साधय साधय हूं फट स्वाहा ॐ श्रीगणेशाय नमः अथ श्रीहनुमान् वडवानरस्तोत्राम् विनियोगः ॐ अस्य श्री, श्री हनुमान्वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वडवानलदेवता रां बीजम् ह्रीं शक्तिं सौं कीलकम् मम समस्त विगन दोस सत्रु सकल राजकुल समोहनार्थे मम समस्तरोगप्रशमनार्थम् आयु आरोग्य ऐश्वरवादिव्यर्थं समस्तपापछयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च स्तोत्रं वाडवानलस्तोत्रं जपमहं करिष्ये ध्यानाम् जवं मारुततुल्यवेगं जितेन्द्रियं बोद्धिमतां वातात्मजं वातात्मजम्बानरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये ॐ राम ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रं सकलदिग्मण्डलं यशोवितान् धवलीकृतजगत्त्रित्रय वज्रदेहरुद्रावतारं लङ्कापुरी दहय उमा अर्गलमन्त्र उददिबन्धनं दशशिरः कृताङ्क सीता स्वसनवायुपुत्र अञ्जनी गर्भसम्भूत श्रीरामलक्ष्मणानन्दकरकपिसैन्यप्रकार सुग्रीवसाहर्करणप्रवतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद चट्टान सर्वजरोचट्टान् सर्व साकनी विद्वन्सन् ॐ राम ह्रीं ॐ नमो भगवते महावीर सर्व सर्वदुःख मुखनिवारणाय ग्रहमण्डलसर्वभूतमण्डल सर्वपितासमण्डलोच्चाटन भूत सर्व भूतज्वर एकाहिकज्वर द्वयाहिकज्वर त्रयाहिकज्वर चतुर्थार्त्तिकज्वर सन्तापज्वर विषमज्वर ताप ज्वर माहेश्वर पज्वर ब्रह्म छिन्दी भूत प्रेत पिचायान उच्चाटय उच्चाटय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं ह भगवते श्रीमहाहनुमते श्रवणचक्षुरभूतानां डाकनीडाकनीनां विषमदुष्टानां सर्वं विषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय सोषय सोषय मोहय मोहय ज्वालाय ज्वालाय प्रहारय प्रहारय सकलमायां भेदय भेदय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्चाटन परबलम् शोभय शोभय सकलवधन मोक्षणं कुरु कुरु शिरः शूल गुल्मशूल सर्वशूला निर्मूलय निर्मूलय नागपाशानन्तवासुकी तक्षकरकोटकालियाना रात्रिचर दिवाचर सर्वान्निविषं कुरु कुरु स्वाहा ॐ राम ह्रीं ॐ नमो भगवते महाहनुमते राजभय चोरभय पर मंत्र पर परविद्याश्चेदय पर छेदय सर्वशत्रुनाशय नाशय असाध्यं साधय साधय हूं फट स्वाहा